विद्महे विष्णुपत्न्यै च धीमहि लक्ष्मी प्रचोदयात्। वाममद्याद्य वामं वाममद्य सवितः सवितरद्य वामं वाममद्य सवितः सवितरद्याद्य सवितर्वामं वामगो सवितरद्याद्य सवितर्वामं सवितर्वामं वामगो सवितः सवितर्वाममुगो वामगो सवितः सवितर्वाममो वाममुगो वामं वाममुष्वश्व उवामं वामभुष्वः उष्वश्व उभुष्वो दिवे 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 दिवेश्व उभुष्वो दिवे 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 दिवेश्वश्व दिवे दिवे वामं वामं दिवे दिवेश्वश्व दिवे दिवे वामं दिवे दिवे वामं वामं दिवे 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 वाममस्मभ्यमस्मभ्यं वामं दिवे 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 वाममस्मभ्यम् दिवे दिव इति दिवे दिवे वाममस्मभ्यमस्मभ्यं वामं वाममस्मभ्यगुं सावीरस्मभ्यं वामं वाममस्मभ्यगुं सावीः अस्मभ्यगुं सावीरस्मभ्यमस्मभ्यगुं सावीः अस्मभ्यमित्यस्माभ्यम् सावीरिति सावीः वामस्य वामस्य हि क्षयस्य हि वामस्य वामस्य हि क्षयस्य क्षयस्य हि क्षयस्य देव देव क्षयस्य हि क्षयस्य देव क्षयस्य क्षयस्य देव भूरेर्भूरेर्देव क्षयस्य क्षयस्य देव भूरे देव भूरेर्भूरेर्देव देव भूरेरया भूरेर्देव देव भूरेरया भूरेरया भूरेर्भूरेरया धिया धिया भूरेर्भूरेरया धिया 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 वामभाजो वामभाजो धिया धिया वामभाजः वामभाजो वामभाजो धिया धिया वामभाजस्याम स्याम वामभाजो धिया धिया वामभाजस्याम वामभाजस्याम स्याम वामभाजो वामभाजस्याम वामभाज इति वामभाजः स्यामेति स्याम नुकं विष्णोर्विष्णोर्नुकं वीर्याणि वीर्याणि नुकं विष्णोर्विष्णोर्नुकं वीर्याणि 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 नुकं वीर्याणि प्रवीर्याणि नुकं वीर्याणि वीर्याणि प्रवीर्याणि वीर्याणि प्रवोचं वोचं प्रवीर्याणि वीर्याणि प्रवोचं वोचं प्रवोचं यो वोचं प्रवोचं यः यो वोचं वोचं यः पार्थिवानि पार्थिवानि यो वोचं वोचं यः पार्थिवानि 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 यो यः पार्थिवानि विभमे विभमे पार्थिवानि यो यः पार्थिवानि विभमे पार्थिवानि विभमे विभमे पार्थिवानि पार्थिवानि विभमे रजागुंसि रजागुंसि विभमे पार्थिवानि पार्थिवानि विभमे रजागुंसि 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 विभमे विभमे रजागुंसि यो रजागुंसि विभमे विभमे रजागुंसि यः मम इति ममे रजागुंसि यो रजागुंसि रजागुंसि यो अस्कभायदस्कभायद्यो रजागुंसि रजागुंसि यो अस्कभायद यो अस्कभायदस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायदस्कभायदुत्तरगो सधस्थगो सधस्थमुत्तरमस्कभायदस्कभायदुत्तरगो सधस्थम् उत्तरगुं सधस्तगुं सधस्तमुत्तरम्
सधस्थमुत्तरमुत्तरगुं सधस्थं विचक्रमाणो विचक्रमाणः सधस्थमुत्तरमुत्तरगुं सधस्थं विचक्रमाणः सधस्थं विचक्रमाणो विचक्रमाणः सधस्थगुं सधस्थं विचक्रमाणस्त्रेधा त्रेधा विचक्रमाणः सधस्थगुं सधस्थं विचक्रमाणस्त्रेधा सधस्थमिति सधस्थम् विचक्रमाणस्त्रेधा त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगाय उरुगायस्त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगायः विचक्रमाण इति विचक्रमाणः त्रेधोरुगाय उरुगायस्त्रेधा त्रेधोरुगायो विष्णोर्विष्णोरुगायस्त्रेधा त्रेधोरुगायो विष्णोः उरुगायो विष्णोर्विष्णोरुगाय उरुगायो विष्णोरराटगोरराटं विष्णोरुगाय उरुगायो विष्णोरराटम् उरुगाय इत्युरुगायः रराटगोरराटं विष्णोर्विष्णोरराटमस्य शिरराटं विष्णोर्विष्णोरराटमसि रराटमस्य शिरराटगुं रराटमसि विष्णोर्विष्णोरसि रराटगुं रराटमसि विष्णोः विष्णोर्विष्णोरस्य सि विष्णोः पृष्ठं पृष्ठं विष्णोरस्य सि विष्णोः पृष्ठं विष्णोः पृष्ठं पृष्ठं विष्णोर्विष्णोः पृष्ठमस्य सि पृष्ठं विष्णोः पृष्ठमसि पृष्ठमस्य सि पृष्ठं पृष्ठमसि विष्णोर्विष्णोरसि पृष्ठं पृष्ठमसि विष्णोः विष्णोर्विष्णोरस्य सि विष्णोष्ण्यत्रे श्न्यत्रे विष्णोरस्य सि विष्णोष्ण्यत्रे विष्णोष्ण्यत्रे श्न्यत्रे विष्णोर्विष्णोष्ण्यत्रे स्थस्थश्न्यत्रे विष्णोर्विष्णोष्ण्यत्रे स्थस्थश्न्यत्रे श्न्यत्रे स्थो विष्णोर्विष्णोस्थश्न्यत्रे श्न्यत्रे स्थो विष्णोः विष्णोर्विष्णोस्थस्थो विष्णोस्योर्विष्णोस्थस्थो विष्णोस्योः विष्णोर्विष्णोस्योरस्य शिष्योर्विष्णोर्विष्णोस्योरसि स्योरस्य शिष्योस्योरसि विष्णोर्विष्णोरसि स्योस्योरसि विष्णोः विष्णोर्विष्णोरस्य सि विष्णोर्ध्रुवं ध्रुवं विष्णोरस्य सि विष्णोर्ध्रुवं विष्णोर्ध्रुवं ध्रुवं विष्णोर्विष्णो